सम्प्रदानकारकम्। पाणिनीव्याकरणशास्त्रे षड्विध कारकाणि सन्ति। कर्ता कर्म च करणं च सम्प्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। षड्विधकारकेषु सम्प्रदानकारकम् इति विषये अद्य वयं ज्ञास्यामः। कर्मणा यमभिप्रैति स सम्प्रदानम् इति पाणिनीय अष्टाध्याय्याम् इदं सूत्रं वर्तते। अनेन सूत्रेण सम्प्रदानसंज्ञा भवति। कर्मणा यम् अभिप्रैति सः सम्प्रदानम् इति पदच्छेदः। पञ्चपदात्मकम् इदं संज्ञासूत्रं वर्तते। तत्र कर्मणा इति तृतीया विभक्ति एकवचनं, यम् इति द्वितीया एकवचनं, अभिप्रैति इति तिङन्तं पदं, सः इति प्रथमा एकवचनं, सम्प्रदानम् इति प्रथमा एकवचनम्। सूत्रस्यार्थः एवं भवति: दानस्य कर्मणा यम् अभिप्रैति सः सम्प्रदानसंज्ञः स्यात् इति। कर्मसंज्ञकेन गवादिद्रव्येण यम् अभिप्रैति शेषित्वेन अध्यवस्यति, शेषित्वं नाम भोक्तृत्वं, भोक्तृत्वेन अध्यवस्यति सः सम्प्रदानम्। ततश्च कस्याः क्रियायाः कर्मणा इति आकाङ्क्षायां दानस्य इति गम्यते। एवं च दानस्य कर्मणा इत्यर्थः आयाति। दानक्रियायाः कर्मणा यम् अभिप्रैति, अर्थात् यस्य अभिप्रायं साधयति सः सम्प्रदानसंज्ञः स्यात् इति सूत्रस्य अर्थः। दानक्रियाकर्मणा कर्ता यम् अभिप्रैति। अत्र अभिप्रैति इति शब्दस्य अर्थः कः इति जिज्ञासायाम् उच्यते, सम्बध्नाति, सम्बन्धुम् ईप्सति वा तत्कारकम्। अर्थात् दानं दत्त्वा कर्ता कर्मसंज्ञकपदार्थस्य येन सह सम्बन्धुम् इच्छति, सम्बन्धं स्थापयितुम् इच्छति, तस्य सम्प्रदानसंज्ञा भवति इति मूलपङ्क्तेः आशयः। एवं च यम् उद्दिश्य दानं दीयते तत्कारकं सम्प्रदानसंज्ञं भवति इत्यभिप्रायेण देयद्रव्योद्देश्यं सम्प्रदानम् इति फलति। अस्य सूत्रस्य उदाहरणम् उच्यते, विप्राय गां ददाति इति। विप्राय, विप्रम् उद्दिश्य अत्र गोकर्मकं दानं भवति। कश्चन राजा विप्रम् उद्दिश्य गां ददाति इत्यर्थके अस्मिन् वाक्ये कर्मसंज्ञकेन गोद्रव्येण राजा विप्रम् अभिप्रैति, विप्रेण सह सम्बन्धं स्थापयितुम् इच्छति। तस्मात् विप्रपदार्थस्य प्रकृतसूत्रेण सम्प्रदानसंज्ञा विधीयते। धात्वर्थश्च अन्योद्देश्येन त्यागानुकूलो व्यापारः। एवं च विप्राय गां ददाति इति देवदत्तकर्तृक विप्रोद्देश्यक गोनिष्ठ त्यागानुकूलो व्यापारः इत्यर्थः आयाति। विप्रोद्देश्यकं गोकर्मकं दानम् इति बोधः भवति। तस्य च सम्प्रदानस्य अनभिहितत्वात् चतुर्थी सम्प्रदाने इति सूत्रेण अनभिहिते सम्प्रदाने चतुर्थी स्यात् इत्यर्थकेन सूत्रेण सम्प्रदानसंज्ञकस्य विप्रपदार्थस्य चतुर्थी विभक्तिः। अतः विप्राय इति प्रयोगः। विप्राय गां ददाति, अनभिहिते सम्प्रदाने चतुर्थी विभक्तिः, अभिहिते तु प्रथमा एव। सम्प्रदानं यदि अभिहितम् अस्ति चेत् तत्र प्रथमा एव स्यात्। यथा दानीयो विप्रः। दानीयो विप्रः, दीयते अस्मै इति दानीयो विप्रः, दानोद्देश्यः विप्रः इत्यर्थः। अत्र कृत्यल्लिटो बहुलम् इति सूत्रेण बहुलं बाहुलकात् सम्प्रदाने अर्थे अनीयर् प्रत्ययः विधीयते। अयम् अनीयर् प्रत्ययः कृत्प्रत्ययः। कृत्प्रत्ययेन सम्प्रदानस्य अभिहितत्वात् सम्प्रदाने प्रथमा एव भवति। सम्प्रदानसंज्ञकः दानीयः विप्रः इति वाक्ये विप्रपदार्थः सम्प्रदानम्, तस्य च अनीयर् प्रत्ययेन सम्प्रदानस्य अभिहितत्वात् विप्रपदे चतुर्थी विभक्तिः न भवति, अपितु अभिहितत्वात् प्रथमा एव। ननु अत्र एकः आक्षेपः आयाति। कर्मणा यमभिप्रैति ससम्प्रदानम् इति सूत्रस्य अर्थः दानस्य कर्मणा यमभिप्रैति ससम्प्रदानसंज्ञः स्यात् इत्येवं स्वीक्रियते चेत् विप्राय गां ददाति इत्याद्युदाहरणेषु दानक्रियाकर्मोद्देश्यस्य एव सम्प्रदानत्वं स्यात्। पत्ये शेते इत्यत्र तु। अकर्मकक्रियोद्देश्यस्य पत्युः सम्प्रदानसंज्ञा कथं स्यात् इति आशङ्कायाम् उच्यते क्रियाग्रहणमपि कर्तव्यम्। तदेवं क्रियया यमभिप्रैति स सम्प्रदानम् इति आर्थोऽयमर्थः। एवं च क्रियोद्देश्यमपि सम्प्रदानम् इति फलति। तेन पत्ये शेते इत्यत्र पत्युः सम्प्रदानसंज्ञा सिद्ध्यति। पतिम् उद्दिश्य शेते इत्यर्थः। इदं च सम्प्रदानं त्रिविधम् इति भर्तृहरिः वाक्यपदीये निरूपयति। अनिराकरणात् कर्तुस्त्यागाङ्गं कर्मणेप्सितम् प्रेरणानुमतिभ्यां च लभते सम्प्रदानताम् इति कारिका वर्तते वाक्यपदीये। एवं च अनिराकर्तृकं, प्रेरकम्, आनुमन्त्रिकम् इत्येवं सम्प्रदानं त्रिविधम्। तत्र अनिराकरणात् सम्प्रदानसंज्ञा यथा सूर्याय अर्घ्यं ददाति। अत्र उद्देश्ये सूर्यादौ प्रवृत्तिनिवृत्त्यन्तरानुकूलव्यापाराभावात् सम्प्रदानसंज्ञा। तत्र हि सूर्यः अर्घ्यं दातुं न तं प्रेरयति, न च तेन दीयमानं निराकरोति। तस्मात् अनिराकरणात् सूर्यस्य सम्प्रदानसंज्ञा। सम्प्रदानत्वात् चतुर्थी विभक्तिः। द्वितीयमस्ति प्रेरणा। प्रेरणा नाम प्रवर्तना। दाने अप्रवृत्तस्य इष्टसाधनत्वादि बोधनम्। विप्राय गां ददाति इति उदाहरणम्। ब्राह्मणो हि गृहस्थमासाद्य तं प्रेरयति मह्यं देहि इति। एवं च प्रेरणात् अत्र विप्रस्य सम्प्रदानसंज्ञा। विप्राय गां ददाति इति। तृतीयं सम्प्रदानम् अस्ति आनुमन्त्रिकं सम्प्रदानम्। उदाहरणं तस्य प्रस्तूयते छात्राय पुस्तकं ददाति इति। स हि छात्रः पुस्तकं दातुं न तं प्रेरयति, तेन च दीयमानम् अनुमन्यते, स्वीकरोति इत्यर्थः। तस्मात् आनुमन्त्रिकम् इदं सम्प्रदानं। सम्प्रदानत्वात् अत्र चतुर्थी विभक्तिः, छात्राय पुस्तकं ददाति इति। सम्प्रदाने या चतुर्थी विभक्तिः तस्य अर्थः उद्देश्यः। एवं च छात्रोद्देश्यकं पुस्तककर्मकं दानम् इति बोधः। एवमेव विप्राय गां ददाति इत्यत्रापि विप्रोद्देश्यकं गोकर्मकं दानम् इति बोधः। कर्मणा यमभिप्रैति स सम्प्रदानम् इति सूत्रविषये वृत्तिकाराणां मतं संक्षेपेण इह प्रस्तूयते। वृत्तिकाराणां मते अन्वर्थसंज्ञेयम्। सम्यक् प्रदीयते अस्मै तत् सम्प्रदानम् इति अन्वर्थसंज्ञा विज्ञानात् दानस्य कर्मणा यम् अभिप्रैति तत्कारकं सम्प्रदानसंज्ञकम् इत्येवं रूपेण अर्थः स्वीक्रियते। अन्वर्थसंज्ञाबलात् दानार्थकधातुयोगे एव अस्य सूत्रस्य प्रवृत्तिः भवति। प्रौढमनोरमायां भट्टोजीदीक्षितः दानशब्दस्य व्याख्यां निरूपयति। दानं च अपुनर्ग्रहणाय स्वस्वत्वनिवृत्तिपूर्वकं परस्वत्व उपादानं दानपदार्थः। स्वस्य कस्यचन वस्तुनः त्यागं कृत्वा तस्य वस्तुनः विषये अन्यस्य कस्यचन स्वामित्वं स्वीक्रियते, तत्रैव दानम् इति शब्देन व्यवहारः भवति। यदि एतादृशः नियतत्यागः नास्ति, अर्थात् किञ्चित् कालं यावत् एव स्वस्य यत्किञ्चित् वस्तु अन्यस्य कृते दीयते चेत्, तर्हि तत्र सा क्रिया दानक्रिया नाम्ना नैव स्वीक्रियते। अत एव अपुनर्ग्रहणाय विप्राय गां ददाति इत्यादि प्रयोगेषु गोनिष्ठ स्वस्वत्व निवृत्ति समानाधिकरण परस्वत्वोत्पत्त्यनुकूल व्यापार रूप क्रियोद्देश्यस्य ब्राह्मणादेरेव विप्रादेरेव सम्प्रदानत्वं सिद्ध्यति। स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वोपादानाभावात् पुनर्ग्रहणाय रजकस्य वस्त्रदाने रजकाय वस्त्रं ददाति इति प्रयोगे सम्बन्धसामान्ये षष्ठी एव, चतुर्थी न भवति। देवदत्तः स्वस्य वस्त्रस्य त्यागं नैव करोति, अपि तु केवलं क्षालनार्थं तद्वस्त्रं रजकस्य समीपे स्थापयति। अतः रजकस्य सम्प्रदानसंज्ञा न भवति, अपि तु सम्बन्धसामान्ये षष्ठी विभक्ति एव। एवं च रजकस्य वस्त्रं ददाति इत्येव प्रयोगः वृत्तिकाराणां मते साधु। रजकाय वस्त्रं ददाति इति प्रयोगः वृत्तिकाराणां मते न भवति। सम्यक् प्रदीयते अस्मै तत् सम्प्रदानम् इति अन्वर्थसंज्ञां स्वीकरोति काशिकाकारः। तेन प्रकृतसूत्रस्य प्रयोगः दानक्रियायाः सन्दर्भे एव भवति इति काशिकाकारस्य मतम् अस्ति। रजकस्य वस्त्रं ददाति इति प्रयोगे तु दानक्रियायाः अभावः वर्तते। वस्त्रस्य नियतत्यागः नास्ति इति कारणात् अत्र सम्प्रदानसंज्ञा न भवति। भाष्यकारमते तु अन्वर्थतायाम् आग्रहो नास्ति। सम्प्रदानसंज्ञायाः प्रसङ्गे भाष्ये अन्वर्थतायाः आग्रहो न दृश्यते। किञ्च भाष्यकारः स्वयमेव खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति एतादृशप्रयोगान् करोति। एवं हि भाष्यकारस्य दानक्रियायाः सन्दर्भे एव सम्प्रदानसंज्ञा इष्टा चेत् खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति प्रयोगप्रसङ्गे भाष्यविरोधापत्तिः स्यात्। अत एव अन्वर्थसंज्ञायां भाष्यकारस्य आग्रहो नास्ति इति कर्मणायमभिप्रैति स्वसम्प्रदानम् इति सूत्रव्याख्यावसरे स्पष्टं भवति। एवं च स्वस्वत्वनिवृत्तिपूर्वक परस्वोत्पादनानुकूल व्यापारवाचक धातु समभिव्याहारे एव सम्प्रदानसंज्ञा इति नियमः नास्ति। अपि च अर्थान्तरवाचक धातु समभिव्याहारे अपि सम्प्रदानसंज्ञा भवति। अत एव रजकाय वस्त्रं ददाति इति प्रयोगे रजकपदार्थस्य सम्प्रदानसंज्ञा सिद्ध्यति। सम्प्रदानत्वात् चतुर्थी विभक्तिः भवति। अत्र दाधातोः अधीनीकरणम् इत्यर्थः। अधीनीकरणं च मलनाशानुकूलं स्थापनम्। वस्त्रनिष्ठ मलनाशरूपसम्बन्धेन भृतिमान् देवदत्तो नाम रजको भवतु इति इच्छया भृतिरूपफलाश्रयत्वेन सम्प्रदानत्वं रजकस्य। अत्र स्वस्वत्वनिरूपकत्व सम्बन्धजन्य भृतिमान् रजको भवतु इति इच्छया रजकस्य उद्देश्यत्वं सम्प्रदानत्वम्। सम्प्रदाने च चतुर्थी विभक्तिः। रजकाय वस्त्रं ददाति इति प्रयोगः भाष्यकारमते साधुः इति उच्यते। खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति प्रयोगे च दाधातोः न्यसनम् इत्यर्थः। एवं च अर्थान्तरवाचक धातु समभिव्याहारे अपि सम्प्रदानसंज्ञा भाष्यकारमते अभीष्टा एव। भाष्यकारः अत्र अन्वर्थसंज्ञां न स्वीकरोति। अत्र हि एकः आक्षेपः उदेति। कर्मणा यम् अभिप्रैति ससम्प्रदानम् इति उच्यमाने अजां ग्रामं नयति इत्यादि प्रयोगस्थले नयति क्रियायाः कर्म अजा, तेन ग्रामप्राप्तिरूपं फलम् अभिप्रैति चेत् ग्रामम् इत्यस्य सम्प्रदानसंज्ञा कुतो न भवति इति आक्षेपः। ग्रामम् इत्यत्रापि सम्प्रदानसंज्ञायाः प्रसङ्गः वर्तते। अत्र वृत्तिकारमते समाधानम् उच्यते। वृत्तिकारः अन्वर्थसंज्ञां स्वीकरोति। अन्वर्थसंज्ञा स्वीकारात् दानस्य कर्मणा यम् अभिप्रैति तस्य सम्प्रदानसंज्ञा उच्यते। अर्थात् दाधातोः प्रयोगे एव सम्प्रदानसंज्ञा भवति। अजां ग्रामं नयति इत्याद्युदाहरणेषु दाधातोः प्रयोगः नास्ति इत्यतः ग्रामस्य सम्प्रदानसंज्ञायाः प्रसङ्गः नास्ति इति वृत्तिकाराः। भाष्यकारमते उच्यते, भाष्यकारस्य तु अन्वर्थसंज्ञायाम् आग्रहो नास्ति इत्येवं चेत् अजां ग्रामं नयति इत्यादौ सम्प्रदानसंज्ञायाः अतिप्रसङ्गः स्यात् इति चेत् न, अजां प्रति ग्रामस्य शेषित्वाभावात् नातिप्रसङ्गः। सूत्रे यम् अभिप्रैति इति वचनेन यम् इति निर्दिष्टस्य शेषित्वं कर्मणश्च शेषत्वं लभ्यते। विप्राय गां ददाति इति प्रयोगे विप्रस्य गां प्रति शेषित्वम् अस्ति, अतः विप्रपदार्थस्य सम्प्रदानसंज्ञा भवति। अजां ग्रामं नयति इति प्रयोगस्थले तु अजां प्रति ग्रामस्य शेषित्वं नास्ति इत्यतः ग्रामपदार्थस्य सम्प्रदानसंज्ञायाः अतिप्रसङ्गो नास्ति। एवं च अजां ग्रामं नयति इत्यादि प्रयोगस्थले भाष्यकारमते अपि नातिप्रसङ्गः, न दोषः। विप्राय गां ददाति इति प्रयोगे तु धात्वर्थश्च अन्योद्देश्येन त्यागानुकूलो व्यापारः। अत्र कर्मणा यमभिप्रैति ससम्प्रदानम् इति सूत्रेण विप्रपदार्थस्य सम्प्रदानसंज्ञा तथा च चतुर्थी सम्प्रदाने इति सूत्रेण सम्प्रदानकारके चतुर्थी विभक्तिः। चतुर्थ्यर्थः अत्र उद्देश्यः। एवं च विप्रोद्देश्यकं गोकर्मकं दानम् इति शाब्दबोधः। वैयाकरणसिद्धान्तकौमुदी दृष्ट्या अस्माभिः अत्र कर्मणा यमभिप्रैति ससम्प्रदानम् इति सूत्रविषये विचारः कृतः।